शृणु वत्स प्रवक्ष्यामि अद्यास्तोत्रं महाफलम्। यः पठेत् सततं भक्त्या स एव विष्णुवल्लभः। मृत्युव्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। द्वौ मासौ बन्धनन्मुक्तिर्विप्रक्तात् श्रुतं यदि। मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि। नौकायं सङ्कटे युद्धे पठनाज्जरमाप्नुयात्। लिखित्वा स्थापयद् गेहे नाग्निचौरभयं क्वचित्। राजस्थाने जयी नित्यं प्रसन्नः सर्वदेवतः। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला। इन्द्राणी अमरवत्यामम्बिका वरुणालये। यमालये कालरूपा कुबेरभवने शुभा। महानन्दाग्निकोणे च वायव्यां मृगवाहिनी। नैऋत्यं रक्तदन्ता च ऐशान्यां शूलधारिणी। पाताले वैष्णवीरूपा सिंहले देवमोहिनी। सुरसा च मणिदीपे लङ्कायं भद्रकालिका। रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे। विरजा ओड्रदेशे च कामाख्या नीलपर्वते। कालिका वङ्गदेशे च अयोध्यायं महेश्वरी। वर्णस्यामन्नपूर्णा गयाक्षेत्रे गैश्वरी। कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा। द्वारकायं महामायं मथुरायं महेश्वरी। क्षुधा त्वं सर्वभूतानं वेला त्वं सगरस्य च। नवमी शुक्लपक्षस्य कृष्णस्यैकादशी परा। दक्षस्य दुहिता देवी दक्षयज्ञविनाशिनी। रामस्य जानकी त्वं हि रावणध्वंसकारिणी। चण्डमुण्डवधे देवी रक्तबीजविनाशिनी। निशुम्भ शुम्भमथनी मधुकैटभघातिनी। विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदा। जया मे जाग्रतः पातु विजया पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वाङ्गसिंहवाहिनी। शिवदूती उग्रचण्डा प्रत्यक्षे परमेश्वरी। विशालाक्षी महामाया।